अथ चतुःसप्ततितमोऽध्यायः श्रीशुक उवाच एवं युधिष्ठिरो राजा जरासन्धवधं विभोः कृष्णस्य चानुभावं तं श्रुत्वा प्रीतस्तमब्रवीत् युधिष्ठिरो उवाच येष्युस्त्रैलोक्यगुरवः सर्वे लोकमहेश्वराः वहन्ति दुर्लभं लब्ध्वा शिरसैवानुशासनम् स भवानरविन्दाक्षो दीनानामीशमानिनां धत्तेऽनुशासनं भूमंस्तदत्यन्तविडम्बनम् नैहेकस्याद्वितीयस्य ब्रह्मणः परमात्मनः कर्मभिर्वर्धते तेजो ह्रसते च यथा रवेः न वै तेजितभक्तानां ममाहमिति माधवः त्वं तवेति च नानाधीः पशूनामिव वैकृताः श्रीशुक उवाच इत्युक्त्वा यज्ञिये काले बभ्रे युक्तान् सरित्युजः कृष्णानुमोदितः पार्थो ब्राह्मणान् ब्रह्मवादिनः द्वैपायनो भरद्वाजः सुमन्तुर्गौतमोऽसितः वसिष्ठस्य वनः कण्वो मैत्रेयः कवशस्त्रितः विश्वामित्रो वामदेवः सुमतिर्जैमिनिः क्रतुः पैलः पराशरो गर्गो वैशम्पायन एव च अथर्वाकश्यपो धौम्यो रामो भार्गवासुरिः वीतिहोत्रो मधुच्छन्द वीरसेनो कृतव्रणः उपहूतास्तथा चान्ये द्रोणभीष्मकृपादयः धृतराष्ट्रः सहसुतो विदुरश्च महामतिः ब्राह्मणाः क्षत्रिया वैश्याः शूद्रा यज्ञदिदृक्षवः तत्रेयुः सर्वराजानो राज्ञां प्रकृतयो नृप ततस्ते देवयजनं ब्राह्मणाः स्वर्णलाङ्गलैः कृष्ट्वा तत्र यथां नायं दीक्षयाञ्चक्रिरे नृपम् हैमाः किलोपकर्णा वरुणस्य यथा पुरा इन्द्रादयो लोकपाला विरिञ्च भवसंयुताः सगणाः सिद्धगन्धर्वा विद्याधरमहोरगाः मुनयो यक्षरक्षांसि खगकिन्नरचारणाः राजानश्च समाहूता राजपत्न्यश्च सर्वशः राजसूयं समीयुः स्म राज्ञः पाण्डुसुतस्य वै मेनिरे कृष्णभक्तस्य सूपमन्नमविस्मिताः अयाजयन्महाराजं याजका देववर्चसः राजसूयेन विधिवत् प्राचेतसमिवामराः सौत्ये हन्यवनीपालो याजकान् सदसस्पतीन् अपूजयन् महाभागान् यथावत् सुसमाहितः सदस्याग्र्यार्हणार्हं वै विमृशन्तः सभासदः नाध्यगच्छन्ननैकान्त्यात् सह देशस्तदाब्रवीत् अर्हति ह्यच्युतः श्रैष्ठ्यं भगवान् सात्वतां पतिः एष वै देवताः सर्वा
देवकालधनादयः यदात्मकमिदं विश्वं क्रतवश्च यदात्मकाः अग्निराहुतयो मन्त्राः सांख्यं योगश्च यत्परः एक एव अद्वितीयोऽसा वैतदात्म्यमिदं जगत् आत्मनात्माश्रयः सभ्याः सृजत्यवतिहन्त्यजः विविधानीह कर्माणि जनयन् यदवेक्षया ईहते यदयं सर्वः श्रेयो धर्मादिलक्षणम् तस्मात् कृष्णाय महते दीयतां परमार्हणम् एवं चेत् सर्वभूतानामात्मनश्चार्हणं भवेत् सर्वभूतात्मभूताय कृष्णायानन्यदर्शिने देयं शान्ताय पूर्णाय दत्तस्यानन्त्यमिच्छत इत्युक्त्वा सह देवोऽभूत् तूष्णीं कृष्णानुभाववित् तच्छ्रुत्वा तुष्टुवुः सर्वे साधु साध्विति सत्तमाः श्रुत्वा द्विजेरितं राजा ज्ञात्वा हार्दं सभासदां समर्हयद्धृषीकेशं प्रीतः प्रणयव्यूहलः तत्पादाभवनिज्ञापः शिरसा लोकपावनीः सभार्यः सानुजामात्यः सकुटुम्बो वहन्मुदा वासोभिः पीतकौशेयैर्भूषणैश्च महाधनैः अर्हयित्वाश्रुपूर्णाक्षो नाशकत् समवेक्षितुम् इत्थं सभाजितं वीक्ष्य सर्वे प्राञ्जलयो जनाः नमो जयेति नेमुस्तं निपेतुः पुष्पवृष्टयः इत्थं निशम्यदमघोषसुतः स्वपीठा दुत्थाय कृष्णगुणवर्णनजातमन्युः उत्क्षिप्य बाहुमिदमाह सदस्यमर्षि संश्रावयन् भगवते परुषाण्यभीतः ईशो दुरत्ययः काल इति सत्यवती श्रुतिः वृद्धानामपि यद्बुद्धिर्बालवाक्यैर्बिभिद्यते यूयं पात्रविदां श्रेष्ठा मामन्ध्वं बालभाषितं सदसस्पतयः सर्वे कृष्णो यत् सम्मतोऽर्हणे तपो विद्याव्रतधरान् ज्ञानविध्वस्तकल्मषान् परमर्षीन् ब्रह्मनिष्ठान् लोकपालैश्च पूजितान् सदस्पतीनतिक्रम्य गोपालः कुलपांसनः यथा काकः पुरोडाशम् सपर्यां कथमर्हति वर्णाश्रमकुलापेतः सर्वधर्मबहिष्कृतः स्वैरवर्ती गुणैर्हीनः सपर्यां कथमर्हति ययाति नैषां हि कुलं शप्तं सद्भिर्बहिष्कृतं वृथापानरतं सश्वत् सपर्यां कथमर्हति ब्रह्मर्षिसेवितान् देशान् हित्वैते ब्रह्मवर्चसं समुद्रं दुर्गमाश्रित्य बाधन्ते तस्य वः प्रजाः एवमादीन्यभद्राणि बभाषे नष्टमङ्गलः नोवाच किञ्चिद् भगवान् यथा सिंहाशिवारुतम् भगवन्निन्दनं श्रुत्वा दुःसहं तत्सभासदः
कर्णौ पिधाय निर्जग्मुः शपन्तश्चेदिपं रुषा निन्दां भगवतः शृण्वन् तत्परस्य जनस्य वा ततो नापैति यः सोऽपि यात्यधः सुकृताच्युतः ततः पाण्डुसुताः क्रुद्धा मत्स्यकैकयसृञ्जयाः उदायुधाः समुत्तस्थुः शिशुपालजिघांसवः ततश्चैद्यस्त्वसम्भ्रान्तो जगृहे खड्गचर्मणि वर्त्सयन् कृष्णपक्षीयान् राज्ञः सदसि भारत तावदुत्थाय भगवान् स्वान्निवार्य स्वयं रुषा शिरः क्षुरान्तचक्रेण जहारापततो रिपोः शब्दः कोलाहलोऽप्यासीत् शिशुपाले हते महान् तस्यानुयायिनो भूपा दुद्रुवुर्जीवितैषिणः चैद्यदेहोत्थितं ज्योतिर्वासुदेवमुपाविशत् पश्यतां सर्वभूताना मुल्केव भुवि खाच्युता जन्मत्रयानुगुणिता वैरसंरब्धया धिया ध्यायंस्तन्मयतां यातो भावो हि भवकारणम् ऋत्विग्भ्यः ससदस्येभ्यो दक्षिणां विपुलामदात् सर्वान् सम्पूज्य विधिवच्चक्रे बभृतमेकराट् साधयित्वा क्रतुं राज्ञः कृष्णो योगेश्वरेश्वरः उवास कतिचिन्मासान् सुहृद्भिरभियाचितः ततोऽनुज्ञाप्य राजान् मनिच्छन्तमपीश्वरः ययौ सभार्यः सामात्यः स्वपुरं देवकीसुतः वर्णितं तदुपाख्यानं मया ते बहुविस्तरं वैकुण्ठवासिनोर्जन्म विप्रशापात् पुनः पुनः राजसूयाबभृत्येन स्नातो राजा युधिष्ठिरः ब्रह्मक्षत्रसभामध्ये शुशुभे सुरराडिव राज्ञा सभाजिताः सर्वे सुरमानवखेचराः कृष्णं क्रतुं च संशन्तः स्वधामानिययुर्मुदा दुर्योधनमृते पापं कलिं कुरुकुलामयम् यो न सेहे श्रियं स्फीताम् दृष्ट्वा पाण्डुसुतस्य ताम् य इदं कीर्तयेद्विष्णोः कर्म चैद्यवधादिकम् राजमोक्षं वितानं च सर्वपापैः प्रमुच्यते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे शिशुपालवधो नाम चतुःसप्ततितमोऽध्यायः।